गणेशाय नमः सूर्य संकाशम काश्यपेय महाद्युति तमोरी सर्व प्रण प्रणतोष्मी दिवाकर चंद्र दधिशंकुषाराभ क्षीरोदाणवसम्भवं नमामि शशिनं सोमं शम्भुर्मुकुटभूषणं मङ्गलं धरणिगर्भसम्भूतं विद्युत्कान्ति समप्रभं कुमारं शक्तिहस्तञ्च मङ्गलं प्रणमाम्यहं बुध प्रियंगुकलिका श्यामेनाम सौम्यं सौम्य तं गुणोपेत तम गुरु प्रणमा गुर च ऋषि काञ्चन कांचन बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पति शुक्र हिमकुण्ड मृणालाभम् नैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गभं प्रणमाम्यहम् शनि नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामातण्डसम्भूतम् तम मामी शनैश्चरम राहु अर्धकायम महवी चंद्रादित्यविमर्दनम सिंहकागर्वसंभूत तम राहु प्रणमाम्यहम केतु पलाशपुष्पशङ्कासं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति श्रीवेदव्यासविरचितम् आदित्यादि नवग्रहस्तोत्रं सम्पूर्णम् फार् डिटेल् इन्फोर्मेशन् Please check the description box. You will get the rest information in the description box. Thank you for listening. Thank you so much. God bless you.